ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಕಾರ್ತಿಕ ಶುಕ್ರವಾರದ ದಿನವಿದು. ಈ ಕಾರ್ತಿಕ ಶುಕ್ರವಾರವು ಅತ್ಯಂತ ಶುಭ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು. ಏಕೆಂದರೆ ಇವತ್ತು ಕಾರ್ತಿಕ ಶುಕ್ರವಾರದ ದಿನ ವೃದ್ಧಿಯೋಗ ಬಂದಿದೆ. ಈ ದಿನ ನಾವು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಕುಬೇರ ದೇವರ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಜೀವನದಲ್ಲಿ ಉತ್ತರೋತ್ತರ ಅಭಿವೃದ್ಧಿಯಾಗುತ್ತದೆ, ಅನಂತಾನಂತ ಸುಖ ದೊರೆಯುತ್ತದೆ, ಸಂತೋಷದ ಕೊರತೆ ಜೀವನದಲ್ಲಿ ಉಂಟಾಗುವುದಿಲ್ಲ, ಸಾಲಬಾಧೆ ನಿವಾರಣೆಯಾಗುತ್ತದೆ ಮತ್ತು ಅಪಾರ ಧನಲಾಭವಾಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಶರೀರದಲ್ಲಿ ದುರ್ಗಂಧ ಬರುವ ಸಮಸ್ಯೆ ಇದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಮನೆಯಲ್ಲಿ ಪೂಜೆಗೆ ಬಿಲ್ವಪತ್ರೆಯನ್ನು ತಂದಾಗ ಆ ಬಿಲ್ವಪತ್ರೆಯನ್ನು ದೇವರಿಗೆ ಇಟ್ಟ ನಂತರ ನೆರಳಲ್ಲಿ ಒಣಗಿಸಿ. ಒಣಗಿಸಿದ ನಂತರ ಅದರ ಚೂರ್ಣವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಚೂರ್ಣವನ್ನು ಸ್ನಾನ ಮಾಡುವ ನೀರಿಗೆ ಹಾಕಿ ಸ್ನಾನ ಮಾಡಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಶರೀರದಿಂದ ಬರುವ ದುರ್ಗಂಧದ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಕುಬೇರ ದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ನಿಧೀಶ್ವರೋ ನಿರಾಲಂಬೋ ನಿಧೀನಾಂ ಪರಿಪಾಲಕಃ ನಿಯಂತಾ ನಿರ್ಗುಣಾಕಾರಃ ನಿಷ್ಕಾಮೋ ನಿರುಪದ್ರವಃ. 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 ನಿಧೀಶ್ವರೋ ನಿರಾಲಂಬೋ ನಿಧೀನಾಂ ಪರಿಪಾಲಕಃ। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। निधीश्वरो निरालम्बो निधीनां परिपालकः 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 नियन्ता निर्गुणाकारः। निष्कामो निरुपद्रवः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः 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 निष्कामो निरुपद्रवः। निधीश्वरो निरालम्बो निधीनां परिपालकः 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 नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। निधीश्वरो निरालम्बो निधीनां परिपालकः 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 नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः।